नमो नमः। वैशाखी अधुना अहं केन्द्रीयसंस्कृतविश्वविद्यालयस्य भोपालपरिसरे ITEC द्वितीयवर्षे पठामि। अधुना अहं न्यायसिद्धान्तमुक्तावल्यानुसारं कार्यकारणभावविषये किञ्चित् वक्तुम् इच्छामि। कार्यं कारणं विना नोत्पद्यते। घटः कार्यं तस्य तन्तवः कारणानि। वृक्षः कार्यं तस्य बीजं कारणं। पुनः लोके घटकपालयोः मध्ये कार्यकारणभावः द्रष्टुं शक्नुमः। अयं च कार्यकारणभावः न्यायदर्शने इत्थं निरूप्यते। घटकपालयोः मध्ये घटः कार्यं कपालः कारणं च भवति। एवं च घटनिष्ठा भवति कार्यता। यो धर्मो यस्यावच्छेदकः सः तद्धर्मावच्छिन्नः इति। न्यायेन कार्यतायाः अवच्छेदकं भवति घटत्वं, तथा च घटत्वावच्छिन्ना भवति कार्यता। कारणं कपालः, कपालनिष्ठा च भवति कारणता। तादृशकारणतायाः अवच्छेदकं भवति कपालत्वं, तथा च कपालत्वावच्छिन्ना भवति कारणता। अत्र घटरूपं कार्यं स्वकारणे कपाले समवायसम्बन्धेन तिष्ठति। तथैव कारणं कपालमपि स्वकारणभूते लघुकपाले तादात्म्यसम्बन्धेन तिष्ठति। एवं च ययोः समानाधिकरण्यं भवति तयोरेव कार्यकारणभावः। इत्युक्तप्रकारेण घटकपालयोः आश्रयः अर्थात् अधिकरणं कपालः भवति। अतः घटकपालयोः कार्यकारणभावः सिद्ध्यति। कार्यकारणनिरूपणं यथा समवायसम्बन्धावच्छिन्ना घटत्वावच्छिन्ना घटनिष्ठा या कार्यता, तादृशकार्यता निरूपिता या तादात्म्यसम्बन्धावच्छिन्ना कपालनिष्ठा या समवायिकारणता तादृशकारणतावान् कपालः इति कार्यकारणभावसम्बन्धः। धन्यवादः।